भट्टाचार्य जी द्वारा रचित महामुक्तर स्तोत्र। भज गोविंदम गोविंदम भज मूढ़मते, संप्राप्ते सन्निहिते काले, नहीं रक्षति डुक्रकरणे। भज गोविंदम गोविंदम भज मूढ़मते, संप्राप्ते सन्निहिते काले, नहीं रक्षति डुक्रकरणे। मूढ़ जहि धनागम तृष्णां, कुरु सद्बुद्धिं मनसि वितृष्णां। मूढ़ जहि धनागम तृष्णां, कुरु सद्बुद्धिं मनसि वितृष्णां। यल्लभसे निज कर्मोपात्तं, वित्तं तेन विनोदय चित्तं। यल्लभसे निज कर्मोपात्तं, वित्तं तेन विनोदय चित्तं। नारीस्तनभरनाभिदेशं, दृष्ट्वा मागामोहावेशं। नारीस्तनभरनाभिदेशं, दृष्ट्वा मागामोहावेशम्। एतन्मासु वशादिविकारं, मनसि विचिन्तय वारं वारम्। एतन्मासु वशादिविकारं, मनसि विचिन्तय वारं वारम्। नलिनीदलगत जलमति तरलं, तद्वज्जीवमतिशय चपलं। नलिनीदलगत जलमति तरलं, तद्वज्जीवितमतिशय चपलं। विधिव्याध्यभिमानग्रस्तं, लोकशोकहतं च समस्तं। विधिव्याध्यभिमानग्रस्तं, लोकशोकहतं च समस्तं। यावद्वित्तोपार्जनशक्तः, तावन्निजपरिवारो रक्तः। यावद्वित्तोपार्जनशक्तः, तावन्निजपरिवारो रक्तः। पश्चाज्जीवति जर्जरदेहे, वार्तां कोऽपि न पृच्छति गेहे। पश्चाज्जीवति जर्जरदेहे, वार्तां कोऽपि न पृच्छति गेहे। यावत् पवनो निवसति देहे, तावत् पृच्छति कुशलं गेहे। यावत् पवनो निवसति देहे, तावत् पृच्छति कुशलं गेहे। गतवती वायो देहापाये, भार्या बिभ्यति तस्मिन् काये। गतवती वायो देहापाये, भार्या बिभ्यति तस्मिन् काये। बालस्तावत् क्रीडासक्तः, तरुणस्तावत् तरुणीसक्तः। बालस्तावत् क्रीडासक्तः, तरुणस्तावत् तरुणीसक्तः। वृद्धस्तावत् चिन्तासक्तः, परिब्रह्मणि कोऽपि नासक्तः। वृद्धस्तावत् चिन्तासक्तः, परिब्रह्मणि कोऽपि नासक्तः। का ते कान्तः कस्ते पुत्रः, संसारोऽयं तीव विचित्रः। का ते कान्तः कस्ते पुत्रः, संसारोऽयं तीव विचित्रः। कस्य त्वं कः कुत आयातः, तत्त्वं चिन्तय तदिह भ्रातः। कस्य त्वं कः कुत आयातः, तत्त्वं चिन्तय तदिह भ्राता।
सत्संगत्वे निस्संगत्वं निस्संगत्वे निर्मोहत्वं सत्संगत्वे निस्संगत्वं निस्संगत्वे निर्मोहत्वं निर्मोहत्वे निश्चलतत्वं निश्चलतत्वे जीवन्मुक्ति निर्मोहत्वे निश्चलतत्वं निश्चलतत्वे जीवन्मुक्ति बयसि गते कः काम विकाराः शुष्के नीरे कः कासाराः बयसि गते कः काम विकाराः शुष्के नीरे कः कासाराः क्षीणे बीते कः परिवाराः ज्ञाते तत्त्वे कः संसारः क्षीणे बीते कः परिवारः ज्ञाते तत्त्वे कः संसारः मा कुरु धन जन यौवन गर्वं हरति निमेषात् कालः सर्वं मा कुरु धन जन यौवन गर्वं हरति निमेषात् कालः सर्वं मायामयमिदमखिलं हित्वा ब्रह्मपदं त्वं प्रविश विदित्वा मायामयमिदमखिलं हित्वा ब्रह्मपदं त्वं प्रविश विदित्वा दिनयामिन्यौ सायं प्रातः शिशिरवसन्तौ पुनरायातः दिनयामिन्यौ सायं प्रातः शिशिरवसन्तौ पुनरायातः कालः क्रीडति गच्छति आयुः तदपि न मुञ्चति आशावायुः कालः क्रीडति गच्छत्यायुः तदपि न मुञ्चत्याशावायुः काते कान्ता धनगत चिन्ता बातुल क्यों तौ नास्ति नियन्ता काते कान्ता धनगत चिन्ता वातुल किं तौ नास्ति नियन्ता त्रिजगति सज्जन संगतिरेका भवति भवार्णौ तरणे नौका त्रिजगति सज्जन संगतिरेका भवति भवार्णौ तरणे नौका द्वादश मञ्जरिकाभिर्शेषः कथितो वैयाकरणशेषः द्वादश मञ्जरिकाभिर्शेषा कथितो वैयाकरणशेषः उपदेशो भूद्विद्यानिपुणैः श्रीमच्छङ्करभगवच्चरणैः उपदेशो भूद्विद्यानिपुणैः श्रीमच्छङ्करभगवच्चरणैः जटिलो मुण्डीलुञ्चितकेशः काषायाम्बर बहुकृतवेषः जटिलो मुण्डीलुञ्चितकेशः काषायाम्बर बहुकृतवेषः पश्यन्नपि च न पश्यति मूढः उदरनिमित्तं बहुकृतवेषः पश्यन्नपि च न पश्यति मूढः उदरनिमित्तं बहुकृतवेषः अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डम् अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डम् अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चत्याशापिण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चत्याशापिण्डम्
अग्रे वह्निः पृष्ठे भानुः रात्रौ चुबुकसमर्पितजानुः अग्रे वह्निः पृष्ठे भानुः रात्रौ चुबुकसमर्पितजानुः करतलभेक्षस्तरुतल्वाषः तदपि न मुञ्चत्याशापाशः करतलभेक्षस्तरुतल्वाषः तदपि न मुञ्चत्याशापाशा कुरुते गङ्गासागरगमनं व्रतपरिपालनमथवा दानं कुरुते गङ्गासागरगमनं व्रतपरिपालनमथवा दानं ज्ञानविहीनः सर्वमतेन मुक्तिं न भजति भजन्मशतेन ज्ञानविहीनः सर्वमतेन मुक्तिं न भजति जन्मशतेन सुरमन्दिरतरुमूलनिवासः शय्याभूतलमजिनं वासः सुरमन्दिरतरुमूलनिवासः शय्याभूतलमजिनं वासः सर्वपरिग्रहभोगत्यागः कस्य सुखं न करोति विरागः सर्वपरिग्रहभोगत्यागः कस्य सुखं न करोति विरागा योगरतो वा भोगरतो वा संगरतो वा संगविहीनः योगरतो वा भोगरतो वा संगरतो वा संगविहीनः यस्य ब्रह्मणि रमते चेतं नन्दति नन्दति नन्दत्येव यस्य ब्रह्मणि रमते चेतं नन्दति नन्दति नन्दत्येव भगवद्गीता किञ्चिदधीता गङ्गाजललौकणिका पीता भगवद्गीता किञ्चिदधीता गङ्गाजललौकणिका पीता सकृदपि येन मुरारिसमर्चा क्रियते तस्य यमेन न चर्चा सकृदपि येन मुरारिसमर्चा क्रियते तस्य यमेन न चर्चा पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनं पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनं इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे रथ्याचरपटविरचितकन्थाः पुण्यापुण्यविवर्जितपन्थाः रथ्याचरपटविरचितकन्थाः पुण्यापुण्यविवर्जितपन्थाः योगी योगनियोजितचेतो रमते बालोन्मत्तवदेव योगी योगनियोजितचेतो रमते बालोन्मत्तवदेव कस्त्वं कोऽहं कुत आयातः कामे जननी को मे तातः कस्त्वं कोऽहं कुत आयातः कामे जननी को मे तातः इति परिभावय सर्वं सारं विश्वं त्यक्त्वा स्वप्नविचारम् इति परिभावय सर्वं सारं विश्वं त्यक्त्वा स्वप्नविचारं त्वयि मयि चान्यत्रैकौ विष्णुः व्यर्थं कोऽप्यसि मयि असहिष्णुः त्वयि मयि चान्यत्रैको विष्णुः व्यर्थं कोऽप्यसि मयि असहिष्णुः भवसमचित्तः सर्वत्र त्वं वाञ्छस्य चिराद्यदि विष्णु
त्वं भवसंचेत्तः सर्वत्र त्वं वाञ्छस्य चिराद्यदि विष्णु त्वं शत्रौ मित्रे पुत्रो बन्धे मा कुरु यत्नं विग्रहसन्धौ शत्रौ मित्रे पुत्रे बन्धौ मा कुरु यत्नं विग्रहसन्धौ सर्वस्मिन्नपि पश्यात्मानं सर्वत्रोत्सृज भेदाज्ञानं सर्वस्मिन्नपि पश्यात्मानं सर्वत्रोत्सृज भेदाज्ञानं कामं क्रोधं लोभं मोहं त्यक्त्वा त्वात्मानं भावयेकोऽहं कामं क्रोधं लोभं मोहं त्यक्त्वा आत्मानं भावयेकोऽहम् आत्मज्ञानविहीना मूढा ते पच्यन्ते नरकनिगूढाः आत्मज्ञानविहीना मूढाः ते पच्यन्ते नरकनिगूढाः गेयं गीतानां सहस्रं ध्येयं श्रीपतिरूपमजस्रं गेयं गीतानां सहस्रं ध्येयं श्रीपतिरूपमजस्रं नेयं सज्जनसङ्गे चित्तं देयं दीनजनाय च वित्तं नेयं सज्जनसङ्गे चित्तं देयं दीनजनाय च वित्तं सुखतः क्रियते रामा भोगः पश्चाद्धन्तशरीरे रोगः सुखतः क्रियते रामा भोगः पश्चाद्धन्तशरीरे रोगः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणं यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम् अर्थमनर्थं भावये नित्यं नास्ति ततः सुखलेशः सत्यम् अर्थमनर्थं भावये नित्यं नास्ति ततः सुखलेशः सत्यं पुत्रादपि धनभाजां भीतिः सर्वत्रैषा विहिता रीतिः पुत्रादपि धनभाजां भीतिः सर्वत्रैषा विहिता रीतिः प्राणायामं प्रत्याहारं नित्यानित्यविवेकविचारं प्राणायामं प्रत्याहारं नित्यानित्यविवेकविचारं जाप्यसमेतसमाधिविधानं कुर्ववधानं महदवधानं जाप्यसमेतसमाधिविधानं कुर्ववधानं महदवधानं गुरुचरणाम्बुजनिर्भरभक्ताः संसारादचिराद् भवमुक्ताः गुरुचरणाम्बुजनिर्भरभक्ताः संसारादचिराद् भवमुक्ताः सेन्द्रियमानसनियमा देवं द्रक्ष्यसि निजहृदयस्थं देवं सेन्द्रियमानसनियमा देवं द्रक्ष्यसि निजहृदयस्थं देवं मूढः कश्चन वैयाकरणो डुङ्क्रकर्णाध्ययनधुरिणः मूढः कश्चन वैयाकरणो डुङ्क्रकर्णाध्ययनधुरिणः श्रीमद्शङ्करभगवत्शिष्यै बोधित असेच्छोदितकर्णः श्रीमद्शङ्करभगवत्शिष्यैः
बुधित आशिच्छोधित कर्णः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते नाम स्मरणाद अन्यमुपायं नहि पश्यामो भवाब्धितरणे नाम स्मरणाद अन्यम् उपायं नहि पश्यामो भवाब्धितरणे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते सम्प्राप्ते सन्निहिते काले नहि नहि रक्षति डुक्करणे सम्प्राप्ते सन्निहिते काले नहि नहि रक्षति डुक्करणे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते सम्प्राप्ते सन्निहिते काले नहि नहि रक्षति डुक्करणे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते सम्प्राप्ते सन्निहिते काले नहि नहि रक्षति डुक्करणे सम्प्राप्ते सन्निहिते काले नहीं नहीं रक्षति डुक्करणे। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्।